नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषुः शिवतमा शिवं बभूव ते धनुः। शिवा शरव्या या तव तया नो रुद्रमृणया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुआ सन्तमया गिरिशन्ताभिचाकशीः। यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीह पुरुषं जगत्। शिवेन वचसा त्वा गिरिसाच्छावदामसि यथा नः सर्वमिज्जगद्यक्ष्मगुं सुमना असत्। अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहिगिश्च सर्वा आञ्जम्भयन्त शर्वा आश्च यातु धान्य। असो यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैसागुं हेडयीमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृणयातिनः। नमो अस्तु नीलग्रीवाय सहस्राच्छाय मीढुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वम् उभयोरात्नियोर्ज्यां याश्च ते हस्त इषवः पराता भगवो वप। अवतत्य धनुस्त्वगुं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव। बीज्यं धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आभूरस्य निसंगतिः। या ते हेतिरमीढुष्टं हस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वं यक्ष्मया परिभुज। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो या इषुधिस्तवारे अस्मन्निधेहितम्।